की जय। देवादिदेव अभिनंदननाथ भगवान की जय। देवादिदेव मूल्य श्री शांतिनाथ कुंथुनाथ तरनाथ भगवान की जय। देवादिदेव विघ्नहरमुसनाथ भगवान की जय। देवादिदेव चिंतामणि पारसनाथ भगवान की जय। देवादिदेव महावीर भगवान की जय। द्वारसंग जिनवाणी माता की जय। परम पूज्य संत शिरोमणि आचार्य भगवान विद्यासागर जी महाराज की जय। परम पूज्य निर्यापक मुनि पंगो श्री सुधा सागर जी महाराज की जय। श्री श्रेष्ठ ते रत्न दीप्ति तोया विवासी चरणा भुजयोग निमिषम अर्हन्ते मुन्नति पद प्रभमा विनाम तन्मूर्ति शोधित विधिं करिष्ये। अथ पूर्ण पूर्वचन सकल भाव पूजा वंदते समय श्री पंचगुरु भक्ति पुरुषम करुसर्गम करोमि। सभी लोग 9 बार नमोकार मंत्र की जाप करेंगे। संस्थापयन्ति पुरोहोति मुखादयस्था सद्भाव लब्धि समयादि निमित्त योगा तत्तैव मोज्जलि धियां कुसुमं क्षिपामि दिव्य पुष्पांजलिं क्षिपामि। श्री काल लिखेंगे। हाँ श्री बनाओ, श्री बनाओ आप उस साइड पहुंचो। हाँ श्री बनाना। श्री पीठ क्लप्ते विशदाक्षितो गए श्री प्रस्तरे पोड़े शशांग कल्पय श्रीवत के चंदिमसीर्ति वार्ता सत्यापयन्ती से माम लिखामि। ओम रम श्री का लेखनम करोमि। पांडुक्षला पर हाथ लगा लो। कनकादीनिवं कमरं पाविनं पुण्यकारिणं स्थापयामि परम पीठे जिनस्वनाय भक्तिदा। ओम श्री पीठ स्थापनं करोमि। श्री जी को एक छत्र हमारे सोदरे पड़े पेट कोंब तल दो जाता पे निवार के वो सितागे बरदस्तनंद जय पाटे पदावली सिंहासने जिने बाबा ते महं से आमि विश्वादिषु वीरान्तान् जन्माप्तौ जिष्णु चर्चितान् स्थापयामि श्रीकाये भक्ता पीठे महोत्सवो। ओम श्री धर्म तीर्थादिनाथ भगवान जन पांडवशिला पीठे सिंहासने तिष्ठ तिष्ठ तिष्ठ। सभी लोग नमोस्तु करेंगे। हे भगवान नमोस्तु नमोस्तु नमोस्तु। सुरेन्द्र क्षीराब्दिवारिरिरपूर्वय दोद्कोम्ब तस्तां दिशानि विविवावियथाह्य संस्थापये कुसुम चंदन भूषितागे सात कुंभे कुंभोगां क्षीराब्दिस्ते पूरितान् स्थापयामि जिन स्नाने चंदनाजि सुचर्चितान्। ओम श्री चतुर्कुल चतुर्कुल स्थापनं करोमि। अर्घ्य ले लो हाथों में। आनंदे निर्वार सोरा प्रमदादिगाने वादित्य पूरे जय शब्द कलाप सस्ते उद्गीय मान जगति पति कीर्ति मेना पितस्थलीं वसुवेदार्चन योल्लसामि। ओम स्मिनाय पिताय जिनाय गंधर्वामिति स्वाहा। विघ्नहरमुसनाथ भगवान की तरफ देवादिदेव विघ्नहरमुसनाथ भगवान के चरणों में सभी का बारंबार नमोस्तु करते हैं। परम पूज्य संत शिरोमणि आचार्य भगवान विद्यासागर जी महाराज के चरणों में बारंबार नमोस्तु करते हैं। परम पूज्य निर्यापक मुनि पुंगव श्री सुधा सागर जी के चरणों में बारंबार सबका नमोस्तु करते हैं। आज की श्रावक श्रेष्ठी श्रीमान श्रीमती गजराबाई अजय कुमार जैन, रानी जैन, प्रदीप कुमार जैन, वंदना जैन, सुधीर जैन, रश्मि जैन, आदिश जैन, सोविका जैन, पुनीत जैन, सिद्धार्थ जैन, साक्षी, अनुष्का, संयम जैन, तानु जैन, भूमि जैन, प्रमोद कुमार जैन, रजनी जैन, समस्त परिवार निवासी बरुआ सागर, हाल हुकाम पेटलावद, उज्जैन, मध्य प्रदेश, समस्त परिवार से श्रीमान स्वर्गीय श्री धर्मचंद जैन की स्मृति में चंदा देवी जयपुर, समस्त परिवार से श्रीमान दिनेश कुमार जैन, रितु जैन, कशिश जैन, अक्षय जैन, मैलोरी है ना, नई दिल्ली समस्त परिवार से तीर्थरक्षक गौरक्षक विधानकर्ताओं के नाम श्री आदेश जैन, शोभिका जैन, सिद्धार्थ जैन, गजराबाई जैन, अजय कुमार जैन, प्रदीप कुमार जैन, सुधीर कुमार जैन, निवासी बरगुआ सागर, रानी हेमलता जैन, उज्जैन। आज इनकी तीर्थरक्षक में शांति धारा भी है और साथ में विधान भी है। और आज के श्रावक श्रेष्ठी सौधर्मिंद बने हैं आज की श्रीमती उषा जैन, देवांचन जैन, संजय जैन, सुनील कुमार जैन, गणेश कुमार जैन, अलवर समस्त परिवार से रेखा जैन, अरविंद जैन, वैभव जैन, करिश्मा जैन, अभि जैन, दिल्ली समस्त परिवार से दिलीप कुमार जैन, पुष्पलता जैन, चांदबाण, गौरव स्वीटी, जयपुर समस्त परिवार से कमला देवी, राजेश जैन, सीता जैन, राजन देवी, शांतु जैन, छाबड़ा, कोलकाता समस्त परिवार से नैना जैन, मनोरमा जैन, नाका मदार अजमेर समस्त परिवार से नीना जैन, राजेश कुमार जैन, प्रियंक जैन, शुभम जैन, हरियाणा सोनीपत हरियाणा समस्त परिवार से राकेश जैन, अभिषेक जैन, अलवर समस्त परिवार से अंजना देवी, महेंद्र कुमार जैन, भाई साय, तपस्या जैन, नीरव जैन, साव शिखा मेहर साय, हितार्थ जैन, सूरत निवासी, इनका आज विधान है। Doctor SKG Patodi, Beena Patodi, Ajmer, Bhaktamar आरती में उन्होंने नाम लिखाया है। उषा जैन, आरोग्यतम समस्त शांति धारकर्ता समस्त परिवार से अब अभिषेक की क्रियाएं प्रारंभ करते हैं। कलश ले लो हाथों में। प्रवंदे रपिने ताप ज्ञात्वापि भक्ति वसिता परिमादिदेवं तं सीये कल्मष गणोन्मतनाय देव शुद्धोदरे रविनयामि महाभिषेकम। अभिषेक करेंगे। ओम ह्रीं श्रीं क्लीं ऐं अर्हं बं मं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्राव द्राव नमोते भगवते श्रीमते पवित्र जलन श्यामति स्वाहा। तीर्थोत्तम वैनिरे क्षीरवादिरूपै स्नापयामि से जन्मातान् जनान् सर्वाधि सिद्धितान्। ओम नृष्टे विश्वादि वीरांतान जले निस्माप्यामिति स्वाहा। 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 सकल भुवननाथं तं जिनेन्द्रं सुरेन्द्रैरभिसृतमाप्तं स्नापकं स्नापयाम यदि बन्धुवाराविन्निरोकोपनिर्मणा प्रवते विभातं भुक्ति सन्भुक्ति लक्ष्मी। ओम नृष्टे विश्वादि वीरांतान निस्माप्यामिति स्वाहा। ओम नृष्टे विश्वादि वीरांतान जले निस्माप्यामिति स्वाहा। ओम नृष्टे विश्वादि वीरांतान जले निस्माप्यामिति स्वाहा। पूरा कलश कर दो, आप भी कर दो पूरा। नाथ भगवान की जय। प्रारंभ करेंगे 108 व्यक्तियों के द्वारा कलश। ओम निरम सुंदर शरीर विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम सुगंधित बपु विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम शीत रहित विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम मलमूत्र रहित विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम हित मित बच्चन सहित विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम अतुल बल विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम शीत रक्त विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम अष्टाधिक सहस्र लक्षण विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम समचतुर संस्थान विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम वज्र विषभ नाशन विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम सुरक्षिता विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम आकाश गमन विशेषण श्री मुनिस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम चतुर्मुख विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम दया दृष्टि विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम उपसर्ग रहित विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम कमलाहार रहित विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम संपूर्ण कला विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम नख केश वृद्धि रहित विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। अपलक दृष्टि विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम छाया रहित विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम सर्वभाषा विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम मृत्यु भाव विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम दिशा निर्मलता विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम निर्मल आकाश विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम सर्व ऋतु फल विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम निर्मल भूमि विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम स्वर्ण कमल विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम सुगंधित पवन विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम जय धुनि विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम गंधोदक वृष्टि विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम कंटक भू रहित विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम पंच आश्चर्य विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम धर्म चक्र विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम अष्ट मंगल विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम अशोक वृक्ष विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम सिंहासन विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम भामंडल विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम छत्रतत्व विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम चतुष्षष्टि चामर विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम पुष्प वृष्टि विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम दुंदुभि विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम दिव्य धुनि विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम अनंत ज्ञान विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम अनंत दर्शन विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम अनंत सुख विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम अनंत बल विशेषण युक्त मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम अवधि ज्ञान बुद्धि रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम मन प्रज्ञान बुद्धि रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम केवल ज्ञान बुद्धि रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम बीज बुद्धि रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम कोष्ठ बुद्धि रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम पदानुसार बुद्धि रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम सभिन्न संसु तत्व बुद्धि रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम दूर स्वादित्य बुद्धि रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम दूर स्पर्शत्व बुद्धि रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम दूर घाणत्व बुद्धि रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम दूरदर्शित्व बुद्धि रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम दूर श्रवणत्व बुद्धि रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम दस पूर्वित्व बुद्धि रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम चतुर्दश पूर्वित्व बुद्धि रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। अब आपको आप इस साइड में नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम प्रज्ञा शमत्व बुद्धि रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम प्रत्येक बुद्धि रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम बादित्य बुद्धि रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम अणुमा विज्ञा रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम महिमा विज्ञा रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम लघुमा विज्ञा रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम गणमा विज्ञा रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम प्राप्ति विज्ञा रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम प्राक्कम विज्ञा रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम ईसत्व विज्ञा रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम वसित्व विज्ञा रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम प्रतिघात विज्ञा रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम अंतर्ध्यान विज्ञा रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम काम रूप विज्ञा रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम नवस्थलगामी चरण क्रिया रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम जल चरण क्रिया रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम जंघा चरण क्रिया रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम फल पुष्पत्त चरण क्रिया रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम अग्निधूम चरण क्रिया रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम मेघधारा चरण क्रिया रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम स्वाहा। रम तंतु चरण क्रिया रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी ओम रम स्वाहा। ज्योतिष चरण क्रिया रिद्धित मुनिस्नाथ जिनेन्द्राय नमः। स्वामी स्वाहा। ओम रम मरुच्चरण क्रियारिद्युक्त समरसनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम उग्र तप रिद्युक्त समरसनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम दीप तप रिद्युक्त समरसनाथ जिनेन्द्राय नमः। शांति ओम स्वाहा। रम तप तप रिद्युक्त समरसनाथ जिनेन्द्राय नमः। शांति ओम स्वाहा। रम महातपा रिद्युक्त समरसनाथ जिनेन्द्राय नमः। शांति ओम स्वाहा। रम घोर तपा रिद्युक्त समरसनाथ जिनेन्द्राय नमः। शांति ओम रम स्वाहा। घोर पराक्रम तपा रिद्युक्त समरसनाथ जिनेन्द्राय नमः। शांति ओम स्वाहा। रम अघोर ब्रह्मचर्य तपा रिद्युक्त समरसनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम त्रियुग बल रिद्युक्त समरसनाथ जिनेन्द्राय नमः। शांति ओम स्वाहा। रम आमसस रिद्युक्त समरसनाथ जिनेन्द्राय नमः। शांति ओम स्वाहा। रम खल्लसद रिद्युक्त समरसनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम जल्लसद रिद्युक्त समरसनाथ जिनेन्द्राय नमः। शांति ओम स्वाहा। रम मल्लसद रिद्युक्त समरसनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम विप्रसद रिद्युक्त समरसनाथ जिनेन्द्राय नमः। शांति ओम स्वाहा। रम सर्वसद रिद्युक्त समरसनाथ जिनेन्द्राय नमः। शांति ओम स्वाहा। रम मुख निर्वसरिद्युक्त समरसनाथ जिनेन्द्राय नमः। शांति ओम स्वाहा। रम दृष्टि निर्वसरिद्युक्त समरसनाथ जिनेन्द्राय नमः। शांति स्वाहा। अंतिम 8 कलश सभी लोग हाथ जोड़ दें, अच्छी श्रद्धा भक्ति से देखेंगे। ओम रम आसी विसृदित सुमनस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम दृष्टि विसृदित सुमनस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम क्षीर श्राव श्रीदित सुमनस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम मधुश्राव श्रीदित सुमनस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम अमृत श्राव श्रीदित सुमनस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम सर्प श्राव श्रीदित सुमनस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम अक्षिण महान श्रीदित सुमनस्नाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम रम अक्षिण महालय रिद्युक्त सुमनस्नाथ जिनेन्द्राय शांति नमः। स्वाहा। ह्रीं श्रीं क्लीं ऐं अर्हं बं मं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं झं झं झिबिं झिबिं छिबिं छिं द्रां द्रां द्रीं द्रीं द्राव द्राव नमोवती भगवती श्रीमती। ॐ ह्रीं क्रों मं पापं खण्डे खण्डे जय जय दय दय पच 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 पच। ॐ नमरं झं झिबिं छिबिं हां सं झं बं यः सा छां छीं छौ छे छौं छं छा छिबिं ह्रां ह्रीं ह्रौ ह्रे ह्रौ ह्रा द्रां द्रीं द्राव द्राव नमोवती भगवती श्रीमती। ठाठा अस्माकं श्रेष्ठिमान प्रतिदिन के शांतिधारका श्रीमान सरोज जी, सुभाष जी, सरोज, रेणु, अंजलि, आरती, आरव, कुमम, कमल, सचिदेवा, सानवी, सोनीपत आदि सोनीपत हरियाणा समस्त परिवार से श्रीरस्तु, वृद्धिरस्तु, तुष्टिरस्तु, पुष्टिरस्तु, शांतिरस्तु, कांतिरस्तु, कल्याणमस्तु स्वाहा। एवं अस्माकं समस्त शांतिधारकर्ता कार्य सिद्धार्थं सर्वविघ्नवर्धनं श्री सर्व परमेष्टि परम पवित्राय नमो नमः। अस्माकं समस्त शांतिधारकर्ता श्री शांति भट्टारक पाद पद प्रसाद सद्धर्म शिवलाय सर्वद्धिरस्तु सद्धर्म स्वस्य स्पर्श स्वर्ग पिसिदंतुना। ओम विश्वाद्या श्री वर्धमान पर्यंत चतुर्विंशति अरहंतो भगवंत सर्वज्ञ परम मंगलदे अस्माकं समस्त शांतिधारकर्ता यमित्तं च सिद्धिं तन्वन्तु सद्धर्म कायसु यमित्तं च सिद्धिं प्रक्षन्तुना। ओम नमोति भगवती श्रीमती श्री पारसिद्धंकर श्री रत्नात्तर रूपाय दिव्य तेजमूर्ति प्रभा मंडल मंडिताय द्वादश सहिताय अनेक चतुष्टय सहिताय समूषण केवल ज्ञान लक्ष्मी सहिताय अष्टादश सहिताय षट चत्वारि सहिताय परमेष्टि पवित्र सम्यक ज्ञान स्वयं सिद्धा बुद्धा परमात्मनि परम सुखा तिलोकमयिताय अनंत संसार चुना अनंत दर्शनाभिर सुखा तिलोक बसंकराय सत्य ज्ञान सत्य भरत भ्रा मंडल मंडिता ऋषि यारका श्रावक श्राविका प्रमुख चतुस्संगो सब विनाशनाय घाती कर्म छंकराय अजराय अवाय अस्माकं श्रेष्ठि श्री श्रीमती गजराबाई जैन समस्त परिवार से अजय कुमार जैन, रानी जैन, प्रदीप कुमार जैन, वंदना जैन, सुधीर जैन, रश्मि जैन, आदिश जैन, सोविका जैन, पुनीत जैन, सिद्धार्थ जैन, सुभी जैन, साक्षी जैन, अनुष्का जैन, संयम जैन, तानु जैन, भूमि जैन, प्रमोद कुमार जैन, रजनी जैन समस्त परिवार से निवासी बरुआ सागर हाल मुकाम पेटलाबाद उज्जैन समस्त परिवार से निरंजन जैन, कल्पना जैन एवं समस्त परिवार से स्वर्गीय श्री धर्मचंद जैन श्री स्मृति में इन्होंने शांति धारा कराई है। चंदा देवी जयपुर समस्त परिवार से श्रीमान दिनेश कुमार जैन, रितु जैन, कशिश जैन, अक्षत जैन, महलोरी नई दिल्ली समस्त परिवार से समस्त शांति धारकर्ता समस्त तीर्थरक्षक गौरक्षक विधानकर्ताओं के नाम श्रीमान श्रीमती गजराबाई जैन, अजय कुमार जैन, प्रदीप कुमार जैन, सुधीर कुमार जैन निवासी बरुआ सागर उज्जैन समस्त परिवार से उषा जैन, दिवानचंद जैन, संजय जैन, सुनील जैन, गणेश जैन अलवर समस्त परिवार से रेखा जैन, अरविंद कुमार जैन, वैभव जैन, करिश्मा जैन, अभि जैन दिल्ली समस्त परिवार से दिलीप जैन, पुष्पलता जैन, चांदबाड़ जैन, गौरव जैन, स्वीटी जैन जयपुर समस्त परिवार से कमला देवी, राजेश जैन, सीता जैन, राजन जैन, शांतनु जैन, छाबड़ा निवास कोलकाता समस्त परिवार से नैना जैन, मनोरमा जैन, नाकामदार अजमेर समस्त परिवार से रीना जैन, राजेश जैन, प्रियंक जैन, शुभम जैन, सोनीपत हरियाणा समस्त परिवार से राकेश जैन, अभिषेक जैन, अलवर विधानकर्ता समस्त परिवार से अंजना देवी, महेंद्र जैन साह, तपस्या जैन, नीरव जैन साह, सिका मेहर साह, तपस यथार्थ जैन, सूरत निवासी समस्त परिवार से विधानकर्ता डॉक्टर SK Jain Patodi, Beena Jain Patodi Ajmer भक्तमर आरती में इन्होंने नाम लिखाया। समस्त परिवार से उषा जैन आरोग्यतम समस्त जो भी व्हाट्सएप टीवी आदि के माध्यम से शांति धारण कर समस्त परिवार के लिए मांगलिक शुभकामनाएं। जिनका आज जन्मदिन हो, जिनका कोई भी मांगलिक कार्य हो, सबके लिए शुभकामनाएं। समस्त श्रावक श्राविका उपस्थित जनानाम व्याधिम घिनंतो व्याधिम घिनंतो व्याधिम घिनंतो श्री जिनाभिषेकम पूजत प्रसाद अस्माकं समस्त शांति धाराकर्ता शिवकानां सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतो। ओम नमते भगवते पिक्षिणा से दुष्कर्म दिव्य तेजमूर्ति नमः। श्री शांतिनाथ शांति कराय सर्वनाशनाय सर्वारोग मित्रनाशनाय सर्वर्ग विनाशनाय सर्वरिष्ट शांति कराय। ओम ह्राम ह्रीम श्याउस नमः। मम सर्वग्नि शांतिम कुरु कुरु, मम सर्वतुष्टिम कुरु कुरु, मम सर्वपुष्टिम कुरु कुरु स्वाहा। मम कामं रति कामं बलि कामं पूर्वं पापं विरम च अग्नि वायु भयां सर्वशत्रु विघ्नां सर्वोपसर्गां सर्वविघ्न भयां सर्वराज भयां सर्वचौर दुष्ट भयां सर्वसाधि सिंहादि भयां सर्वज्ञर भयां सर्वदोष व्याधनां च सर्वपरमन्त्रां सर्व आत्मघातं परघातं च सर्वसूरोगं कुचिरोगं अचिरोगम सरोगम जरोगम च सर्व नरमारे सर्व वजस गोस्मय स्मारे सर्व सस्य धान वृक्ष लता गुल पत्त पुष्प फल मारे सर्व राष्ट्र मारे सर्व भूल वेता साकनी डाकनी भयानी सर्व वेदनियाम सर्व मोहनियाम सर्व स्मारे। अस्माकं श्रेष्ठ श्रीमती गजराबाई जैन, अजय कुमार जैन, रानी जैन, प्रदीप कुमार जैन, वंदना जैन, सुधीर कुमार जैन, रश्मि जैन, आदिश जैन, शोभिका जैन, पुनीत जैन, सिद्धार्थ जैन, सुवी जैन, साक्षी जैन, अनुष्का जैन, संयम जैन, तानु भूमि, प्रमोद कुमार जैन, रजनी जैन समस्त परिवार से निवासी बरुआ सागर हाल मुकाम पेटलाबाद उज्जैन मध्य प्रदेश समस्त परिवार से समस्त शांति धारा कर्ता श्रेष्ठ श्रीमान स्वर्गीय श्री धर्मचंद जैन की स्मृति में चंदा देवी जयपुर समस्त परिवार से दिनेश कुमार जैन, रितु जैन, कशिश जैन, अक्षय जैन, महलोरी नई दिल्ली समस्त परिवार से समस्त तीर्थरक्षक समस्त गौरक्षक समस्त विधानकर्ता समस्त परिवार से अशुभ कनिज दुखानी अशुभ कनिज दुखानी अशुभ कनिज दुखानी दुष्ट जन कितान मंत्र तंत्र दृष्टि मिष्टि छिदोषान सर्वदुष्ट देव दानव वीर नर नाहर से योगनिक कृदोषान सर्वाष्ट कुल नाग जनित विस्मयानी सर्व स्थापन जंगल सर्वाधिक कृदोषान सर्व सिंहाष्ट पदाधिक कृदोषान पर शत्रु कित मर्चदम विदेशम मोहन मुदति छित नारिली समस्त कार्य निर्विघ्न संपन्नातम चक्र विक्रम सत्य तेज बल सौर वीर शांतिम पूरे पूरे सर्व जीवानंदनाम सर्व जनानंदनाम सर्व अभ्यानंदनाम सर्व गोकुलानंदम च सर्व राजानंदनाम सर्व ग्राम नगर कीट करवट मट्टम पट्टम दो संवानंदनाम सर्वानंदनम कुरु कुरु स्वाहा। इस सुगम तकले के सुव्याधि व्यसन वर्जितम अभ्यम क्षेम आरोग्यम स्वस्तिरस्तु विदते श्री शांतिरस्तु शिवमस्तु जयोस्तु नित्यमायुरस्तु। श्रीमती गजराबाई जैन, अजय कुमार जैन, रानी जैन, प्रदीप कुमार जैन, वंदना जैन, सुधीर जैन, रश्मि जैन, आदिश जैन, शोभिका जैन, पुनीत जैन, सिद्धार्थ जैन, सुबी जैन, साक्षी जैन, अनुष्का जैन, संयम जैन, तानु भूमि, प्रमोद, रजनी जैन समस्त परिवार से निरंजन जैन, कल्पना जैन एवं समस्त परिवार से निवासी बरुआ सागर हाल मुकाम पेटलाबाद उज्जैन मध्य प्रदेश समस्त परिवार के लिए मांगलिक शुभकामनाएं। स्वर्गीय श्री धर्मचंद जैन की स्मृति में इन्होंने शांति धारा कराई। चंदा देवी जैन जयपुर समस्त परिवार से दिनेश कुमार जैन, रितु जैन, कशिश जैन, अक्षय जैन, महलोरी नई दिल्ली समस्त परिवार से समस्त तीर्थरक्षक गौरक्षक विधानकर्ताओं के नाम श्रीमती गजराबाई जैन, अजय कुमार जैन, प्रदीप कुमार जैन, सुधीर कुमार जैन निवासी बरुआ सागर उज्जैन समस्त परिवार से उषा जैन, देवांचन जैन, संजय जैन, सुनील जैन, गणेश जैन अलवर समस्त परिवार से रेखा जैन, अरविंद कुंद, वैभव जैन, करिश्मा जैन, अभि जैन दिल्ली समस्त परिवार से दिलीप, पुष्पलता जैन, चांदबाड़, गौरव सोटी जयपुर समस्त परिवार से कमला देवी, राजेश जैन, सीता जैन, राजन जैन, शांतनु जैन छाबड़ा कोलकाता समस्त परिवार से नैना जैन, मनोरमा जैन नाकामदार समस्त परिवार से रीना जैन, राजेश जैन, प्रियंक जैन, शुभम जैन सोनीपत हरियाणा समस्त परिवार से राकेश जैन, अभिषेक जैन अलवर समस्त परिवार से अंजना देवी, महेंद्र भाई साह, तपस्या, नीरव साह, शिखा, मेहर साह, यथार्थ जैन सूरत आज विधान करता है समस्त परिवार से डॉक्टर अनूप अंबर इंदौर समस्त परिवार से इनका भी आज विधान है। डॉक्टर SK Jain Patodi, Beena Patodi Ajmer समस्त परिवार से उषा जैन आरोग्यतम समस्त जो भी व्हाट्सएप टीवी आदि के माध्यम से शांति धारक हैं समस्त परिवार के लिए मांगलिक शुभकामनाएं। समस्त श्रावक श्राविका उपस्थित जनानां तुष्टिरस्तु तथास्तु पुष्टिरस्तु तथास्तु समृद्धिरस्तु तथास्तु कल्याणमस्तु तथास्तु सुखमस्तु तथास्तु वृद्धिरस्तु तथास्तु दीर्घरस्तु तथास्तु कुलगोत्रधनानि सदा सन्तु तथास्तु सद्धर्म शिवलय सर्वद्धिरस्तु तथास्तु ओम ह्रीं श्रीं क्लीं ऐं नमः शिवाय अनादितरणं सरशान्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं नमः शिवाय अनादितरणं सरशान्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं नमः शिवाय अनादितरणं सरशान्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं झीं छीं ग्रौं रक्ष रक्ष अरिष्ट निवारक मुंशनाथाय नमः। ओम ह्रीं श्रीं झीं छीं ग्रौं रक्ष रक्ष अरिष्ट निवारक मुंशनाथाय नमः। ओम ह्रीं श्रीं झीं छीं ग्रौं रक्ष रक्ष अरिष्ट निवारक मुंशनाथाय नमः। ओम ह्रीं श्रीं क्लीं ऐं बड़े बाबा अरहम नमः। ओम ह्रीं श्रीं क्लीं ऐं बड़े बाबा अरहम नमः। ओम ह्रीं श्रीं क्लीं ऐं बड़े बाबा अरहम नमः। ओम जगत शांति करसि शांतिनाथ सर्वत्र शांतिं कुरु कुरु स्वाहा। ओम जगत शांति करसि शांतिनाथ सर्वत्र शांतिं कुरु कुरु स्वाहा। ओम जगत शांति करसि शांतिनाथ सर्वत्र शांतिं कुरु कुरु स्वाहा। आयुर्बल विलासं सकल सुकुलित सुनल्पं धीरं वीरं शरीरं निरूपं तुनिचित्ते कीर्तिं सिद्धिं विद्धिं समिद्धिं प्रत्युत्युच्चै प्रतापं कांतिं शांतिं समाधिं रक्तयुक्तमात्मा शांति धारा संपूजिकानां पितपालिकानां यतीन्द्र सामान्य तपोधनाना दिशाष्टिराष्ट्रस्य पुरशिरग करोतु शांतिं भगवान जिनेन्द्र करोतु शांति भगवान जिनेन्द्र करोतु शांति भगवान जिनेन्द्र। बोले देवादिदेव विघ्ननाथ भगवान की जय।